वरादित्याय व्यानाय स्वाहा इदमादित्याय व्यानाय इदं नमः ॐ भूर्भुवः स्वरग्निवायुवायुतेभ्यः प्राणापानव्यानेभ्यः स्वाहा इदमग्ने वायुवायुतेभ्यः प्राणापानव्यानेभ्यः इदं नमः आपो ज्योतिरसुहृतं ब्रह्म भूर्भुवः स्वरो स्वाहा ॐ यं वेदां देवगणाः पितरश्च उपासते तया मामद्यमेधयाज्ञे मेधाविनं कुरु स्वाहा ॐ विश्वानि देव सवितर्दुरितानि परासुव यद्भद्रं तन्नः सुवा स्वाहा ॐ अग्नेन यसुपतारायि अस्मान् विश्वानि देव वयुनानि विद्वान् युयोग्यस्मज्जुहुरानमेनो भूयिष्ठां तेन मम किं विधेम स्वाहा ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेवृष्मयामृत्योर्मुक्षीयमामृतात् त्र्यम्बकं यजामहे सुगन्धिं प्रतिवेदनम् उर्वारुकमेवृष्मयामृत्योर्मुक्षीयमामृतात् ॐ पृथिवी शान्तिरन्तरिक्षं शान्तिर्जलं शान्तिरापः शान्तिः रोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवा शान्ति सर्वे मे देवा शान्ति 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 शान्तिर्दावे शान्तिभिः सर्वशान्तिभिः शमयामोहं यदि अघोरं यदि अघोरं यदि अपापं तच्चान्तं तच्छिवं सर्वमेव शमस्तु न स्वाहा ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च स्वाहा ॐ आब्राह्मन् ब्राह्मणो ब्रह्मवर्चसे जायताम् आराष्ट्रे राजन्यः शूरैषभ्यो दिव्यादि महारथो जायताम् दोग्रीधेनुरोडानडुवान् आशुः शक्तिः पुरन्दर्योषा जिष्णुरतेष्टाः सवेयो युवास्य यजमानस्य वीरो जायताम् निकामे निकामेनः पर्जन्यो वर्षतु फलवत्यो न ओषधयः पश्यन्ताम् योगक्षेमो नः कल्पतां स्वाहा यदस्य कर्मणो अद्यरीरिचं यद्वान्यो न विहाकरम् अग्निष्टस्विष्टकृतविद्यात् सर्वं स्विष्टं सुकृतं करोतु मे अग्नये स्विष्टकृते सुकृतहुते सर्वप्रायश्चित्ताहुतेनां कामानां समर्पयित्वे सर्वान्नः कामान् समर्पय स्वाहा इदमग्नये स्विष्टकृते इदं नमः ॐ स्वाहा इदं प्रजापतये इदं नमः ॐ सर्वं वै पूर्णं स्वाहा ॐ सर्वं वै पूर्णं स्वाहा ॐ सर्वं वै पूर्णं स्वाहा
महि देहि ॐ वीर्यमसि वीर्यं महि देहि ॐ बलमसि बलं महि देहि ॐ ओजोऽसि ओजो महि देहि ॐ मन्युरसि मन्युं महि देहि ॐ सरोऽसि सरो महि देहि ॐ तनूपा अग्नेऽसि तन्वं मे पाहि ॐ आयुर्दा अग्नेऽसि आयुः मे देहि ॐ वज्रोदा अग्नेऽसि वज्रो मे देहि ॐ अग्नेयन्मे तन्वा ऊनं तन्वा आग्निना ॐ मेधा मे देवः सविता आददातु ॐ मेधा मे देवी सरस्वती आददातु ॐ मेधा मे अश्विनौ देवा वदत्तां पुष्करस्रज ॐ असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्युर्मा मृदङ्गमय सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् तदेव वर्षतु पर्जन्यः पृथिवी सस्यशालिनी लोकोऽयं शोभरहितः सज्जनाः सन्तु निर्भयाः स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महिमहि